पुरुषो यद्यस्तृषि स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः। अथावाच सर्वस्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः। अतीतः पन्थानं तव च महिमा वाङ्मनसयो अतद्व्यावृत्यायं चकितं विधत्ते श्रुतिरपि। सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वरवाची नेपत्ये न मनः कस्य न वचः। मधुस्पीता वाचा परममृतं धनविधौ। स्तुतीनामाचर्यां भुवि जननी ते विस्तरगुणे मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता। तवैश्वर्यं यत्तज्जगदुदयरक्षाप्रलयकृत् त्रयीवस्तु व्यस्तं तिसृषु गुणं भिन्नासु तनुषु। अभव्यानामस्मिन् वरदरमणीयामरमणि विहन्तुं व्याक्रोशीं विदधति इह के जडधियः। किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च। अतर्प्यैश्वर्ये त्वय्यनवसर्दुस्थो हतधियः कुतर्कोऽयं कांश्चित् मुखरयति मोहाय जगतः। अजन्ते लोका किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिर्नादृत्य भवति। अनीशो वा कुर्यात् भुवनजनने कः परिकरः यतो मन्दास्त्वां प्रत्यमरवर्षंशेरते इमे। त्रयी सांख्यं योगः पशुपतिमतं वैष्णवमिति पुरभिन्ना भेदः प्रत्यक्षपथमिति च। रुचीनां वैचित्र्याभृजुकुटिलनानापथजुषा नृणामेको गम्यस्त्वमसि पयसामर्णव इव। महोक्षः खत्वाङ्गं परशुरजिनं भस्मफणिनहि कपालं चेपि यत्तव वरदतन्त्रोपकरणम्। सुरास्तां वृद्धिं दधति तु भवद्भूप्रणिहिताम् न हि स्वात्मा रामं विषयं मृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलमपरस्त्वद्ध्रुवमिदम् परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये। समस्तेऽप्येतस्मिन् पुरमथनते विस्मितैव स्कुवञ्जिह्रेमि त्वां न खलु ननु ऋष्कमुखरता।
तवैश्वर्यं यत्नाद्यदुपरि विर्निञ्चिरधिरधः परिच्छेत्तुं यातावनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धा भरगुरुगृणद्भ्यां गिरिशयत् स्वयं तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्यत् त्रिभुवनमवैरव्यतिकरम् दशास्यो यत्बाहुनभृतरणकणूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबले स्किरायास्त्वद्भक्तेस्त्रिपुरहरविस्फुर्जितमिदम् अमुष्यत्तत्सेवासमधिगतसारं भुजवनम् बलात् कैलासेभिः तदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठात्वय्यासि ध्रुवमुपचितो मुह्यति खलः यत्त्रिंशुत्राम्रो वरद परमो जैरभ्यसते इहश्चक्रे वार नैजमदितेयस्त्रिभुवनः महोच्चित्रं कस्मिन् वरिवसितरिपुञ्जरयो न तस्यात्युन्नत्यै भवति शिरसि स्वयमनतिः उतलद्ब्रह्मार्गक्षय च गिलवेवासुरकुपो अविधेयस्याश्रित्यस्त्रिनयनवशं सम्भतवभहो शिगर्माशहत्तन्त्रे तव न कुरुतेरश्रयमहो ऋतारोतिष्याथो भुवनभरकुम्भप्यस्मिनवो असुरसुरन्यं वैरचितस्य विरं मुमुरे